वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायां भवतां समेषां स्वागतमस्ति। अहं पंकज कुमार व्यासः हरियाणा संस्कृत विद्यापीठ बघोलायां व्याकरण विभागे सहायकाचार्य रूपेण अध्यापयामि, तत्र कार्यं करोमि। अद्य भवतां कृते परमलघुमञ्जूषायां नामार्थ निर्णयस्य द्वितीयः पाठः भवति। तत्र लिंगं नामार्थः इति पक्षः, लिंगस्य शब्दनिष्ठत्वं, संख्या नामार्थः इति पक्षः, कारकं नामार्थः इति पक्षः, अनन्तरं षट्कं नाम शब्दोऽपि नामार्थः पंचकसहितः, पंचकसहितं शब्दोऽपि नामार्थः इति पक्षः। एते सर्वेपि पक्षाः अस्माकं मुख्यांशत्वेन अत्र वर्तन्ते अस्मिन् पाठे। इतः प्राक्तन पाठे जातिः अथवा व्यक्तिः नाम स्वार्थ शब्देन जातिः स्वीकार्या उत व्यक्तिः स्वीकार्या इति तत्र मतमतान्तररीत्या सम्यक् विचारितं। नाम्नि उच्चारिते स्वार्थ द्रव्य लिंग संख्या कारकाणां क्रमिकोपस्थित्या पंचकं मिलित्वैव पंचकं प्रातिपदिकार्थः इति मुख्य सिद्धान्तः यद्यपि वर्तते, तथापि प्रथमे पाठे अस्माभिः, प्रथमे पाठे नाम गते पाठे जातिः नामार्थः उत व्यक्तिः इति तत्र ग्रंथकारेण व्यक्तिरेव नामार्थः इति पक्षः तत्र स्वीकृतः स्वार्थशब्देन। जातिशक्तिवादिनो भवन्ति मीमांसकाः। ते व्यक्त्यानन्त्यात् शक्त्यानन्त्यापत्तिरूप दोषः वर्तते, तस्मात् लाघवात् प्रतिव्यक्ति अनुगतायां जातावेव शक्तिकल्पनम् उचितम् इति प्रतिपादयन्ति। तत्र तत्पक्ष साधकयुक्तयश्च प्रदर्शिताः तैः तद्यथा शब्दानां जातौ शक्तिः लाघवात् व्यक्तीनाम् आनन्त्येन गौरवात्, नाग्रहीत विशेषणा बुद्धिः विशेष्येषु उपजायते इति न्यायेन विशेषणे शक्तिः विशेष्ये लक्षणा स्वीकारात्, अनन्तरं विशेष्यं नाभिदागच्छेत् क्षीणशक्तिर्विशेषणे इत्यनेन न्यायेन अन्याभिश्च युक्तिभिः जातौ शक्तिः साधिता। साधितायामपि शक्तौ तत्र व्यक्तौ शक्त्यंगीकारे एकस्याः व्यक्तेः बोधानन्तरम् अपरस्याः व्यक्तेः भानं न भवति। तदर्थं लक्षणा आश्रयणीया। लक्षणा यद्यपि जातिशक्तिवादिभिरपि आश्रीयते, परन्तु संबंधे भेदः इत्यादिकं तैः प्रतिपादितं, परन्तु एवं साधितायामपि जातौ शक्तौ व्यक्तिशक्तिवादे मते स्थित्वा ग्रंथकारेण तस्याः युक्तेः खण्डनं च कृतं। तस्य खण्डनप्रकारः नेक्स्ट अस्माभिः विस्तरेण प्रतिपादितं, मन्ये भवद्भिः सम्यक् ज्ञातञ्च। तदित्थं गोत्वमस्ति इत्यर्थे अन्वय अनुपपत्त्यभावेन गौरस्ति इति प्रयोगे व्यक्तिभान अनापत्तेः व्यक्तीनाम् आनन्त्येपि शक्यतावच्छेदक जातेः उपलक्षणत्वेन तदेक्येन च तादृश जात्युपलक्षित व्यक्तौ शक्ति स्वीकारेण अनंत शक्ति कल्पना विरहेण नास्ति गौरवम्। नाग्रहीत इति न्यायस्य च विशेषण विशिष्ट विशेष्य बोधे तात्पर्येपि मीमांसकोक्त तात्पर्ये मानाभावः। मीमांसकैः किमुक्तं, तत्र एकत्र शक्तिः स्वीक्रियते अपरत्र लक्षणा इत्यादि रीत्या तत्र मानाभावः। जातेः उपलक्षकत्वेन तदाश्रय सकल व्यक्तिबोधेन व्यक्त्यंतर बोधा प्रसंगा भंगोपि नास्ति, एवंच तेन अन्ते व्यक्तावेव शक्तिकल्पनम् उचितम् इति आयातम्। ततः अग्रे ये त्रयः पक्षाः अवशिष्टाः नामार्थ विषये, तथैव शब्दोपि शाब्दबोधे भासते इति पंचक सहितं शब्दोपि नामार्थः इति अपरोपि कश्चन पक्षः तत्र उपस्थापितः। एतेषां चतुर्णामपि पक्षाणाम् अत्र विचारः क्रियते अद्यतन पाठे।
तत्र प्रसंगसंगत्या लिंगम किम लोके प्रतीयमानम अर्थनिष्ठम ग्राह्यम उत शास्त्रे शब्दनिष्ठमिति विचारोपि अत्र करिष्यते। लिंगम नामार्थ लिंगमपि नामार्थः इति पक्ष विचारणवेलायां तस्मादत्र मुख्याः विचार्यमाणाः अंशाः यथा सूचिताः पुनः कथयामि। स्वार्थ द्रव्य सहितं लिंगम नामार्थः, लिंगम शब्दनिष्ठम उत अर्थनिष्ठम इति विचारः। स्वार्थादि त्रय सहित संख्या नामार्थः, स्वार्थादि चतुष्टय सहित कारकम नामार्थः। एतत् सर्वेण समुदितः शब्दः नामार्थः इत्यादि पक्षाः मुख्यांशाः भवन्ति अद्यतन पाठे। तत्र लिंगम नामार्थ इति पक्षस्य उपस्थापनम् अधुना क्रियते। पूर्व पाठे जातिः नामार्थः इति पक्षे जातौ शक्तिः इति निरस्य व्यक्तिः नामार्थ इति निरूप्य च एतत् त्रिकं नाम स्वार्थ द्रव्य लिंगानि नामार्थः इति पक्षं निरूपयितुं ग्रंथकारः एवं तत्र आरभते उपक्रमते। लिंगमपि नामार्थः प्रत्ययानां द्योतकत्वात् अन्यथा वागुपानत् इत्यादि शब्देभ्यः इयं तव वागिति स्त्रीत्वबोध अनापत्तेः। कोऽयं भावः इत्युक्ते स्वमोर्नपुंसकात् ह्रस्वोनपुंसके प्रातिपदिकस्य इत्यादि प्रामाण्येन वेदाः वाक् मधु इत्यादौ प्रकृतिमात्रेण पुंस्त्वादेर्बोधेन च लिंगमपि प्रातिपदिकार्थः इति ज्ञायते। अपि शब्देन स्वार्थद्रव्योरपि ग्रहणम्। तत्र लिंगमेव नामार्थः इति नोच्यते। लिंगमपि नामार्थ नाम स्वार्थ द्रव्योः ग्रहणं कृत्वा तद्द्वयेन सहितं लिंगमपि नामार्थ इति अर्थः। तद्धि जाति व्यक्ति इति द्वयं द्विकम् इति शब्देन व्यवह्रियते। तद्द्वययुतं लिंगं नाम त्रिकं प्रातिपदिकार्थः। तदेव ग्रंथे मूलेऽपि उक्तं यदि लिंगं न नामार्थः तर्हि वाक् उपानद इत्यादौ त्रित्वस्य बोधः एव न स्यात् इति। अनया रीत्या पक्षस्य उपस्थापनं संक्षेपेण कृतं ग्रंथकारेण। तन्मध्ये लिंगं किं शब्दनिष्ठं भवति वा उत अर्थनिष्ठं भवति वा लौकिकम् इति पक्षम् आरभते। तत्र लिंगं वस्तुतः शब्दनिष्ठमेव। सिद्धान्तपक्षे तस्य प्रस्तावः अधुना क्रियते। यथा शास्त्रकार ग्रंथकारः प्रास्तावित अयमिति व्यवहार विषयत्वं मूलमुच्यते मया। अयमिति व्यवहार विषयत्वं क्लीबत्वम् इति विलक्षणं शास्त्रीयं स्त्रीपुं नपुंसकत्वम्। अतएव खट्वादि शब्द वाच्यस्य स्तनकेशादि मत्वरूप लौकिक स्त्रीत्वाभावेपि तद्वाचकात् टाबादि प्रत्ययः इति मूलपंक्तिः। अस्य मूलोक्तस्य अयमाशयः। स्तनकेशवती स्त्री स्याल्लोमशः पुरुषः स्मृतः उभयोरन्तरं यच्च तदभावेन पुंसकम् इति प्रसिद्धकारिकया लौकिकलिंग विषये सूचितम्। एतादृश लौकिकलिंगस्य खट्वादिषु अपराणिषु अचेतनेषु अभावात् शास्त्रे स्त्रीत्वप्रयुक्तं कार्यं न स्यादिति शास्त्रीयं लिंगमिह शास्त्रे गृह्यते। एवं लौकिकपुंस्त्वस्य दाराशब्दवाच्ये अभावेन तद्वाचकशब्दस्य पुंस्त्वाभावे दारानिति पुंसी विहितं तस्मात् छसोः नपुंसी इति नत्वं न सिद्ध्येत्। अतः लौकिकलिंगम् अत्र न ग्राह्यम् अपितु शास्त्रीयं पारिभाषिकं लिंगम् अत्र शास्त्रे ग्राह्यमिति। किं तत् पारिभाषिकं लिंगम् इति चेत् सत्वरजस्तमो गुणानां साम्यावस्थानपुंसकत्वम्, आधिक्यं पुंस्त्वम्, अपचयः स्त्रीत्वम् एतादृश पारिभाषिक लिंगस्य खट्वादिषु अपि संभवात् न तत्र टाबाद्यनुपपत्तिः। उपचयापचयादेः विरुद्धस्य एकत्रार्थे तीरादौ समावेशा योगात् तटः तटी तटम् इत्यादि व्यवहार अनुपपत्तिः। किंच सर्वविकाररहिते परब्रह्मणि उपचयाद्य संभवात् आत्मा ब्रह्मेति पुंस्त्व नपुंसकत्वयुक्त
व्यवहार अनुपपत्तिश्च इत्यतः लिंगम नार्थनिष्ठम् अपितु शब्दनिष्ठम् इति स्वीकार्यम्। पुल्लिंगः शब्दः इति सामानाधिकरण्येन व्यवहारात् आंगो नास्त्रियां तस्माच्छसो नः पुंसि स्वमोर नपुंसकाद इत्यादि शास्त्र प्रामाण्याच्च भाष्योक्त पारिभाषिक लिंगस्य शब्दनिष्ठत्वं सिद्ध्यति। उपचय अपचयाद्यात्मक लिंगस्य अर्थनिष्ठत्वं स्यात् तर्हि तटः तटी तटमित्यादौ लिंगत्रय निमित्तक कार्याणाम् असिद्धिः परस्पर विरुद्धायाः उपचयाद्यवस्थायाः एकत्र शब्दे अनवस्थानात् आत्मा ब्रह्म इत्यस्यापि अनुपपत्तिः स्यात् इति लिंगस्य शब्दनिष्ठत्वम् इति सिद्धान्तः। अत्र कश्चन प्रश्नः मनसि आयाति। भाष्योक्त पारिभाषिक लिंगस्य शब्दनिष्ठत्वम् इति स्वीकारेपि एकस्मिन् शब्दे विरुद्धलिंगानां कथं समावेशः स्यात्? समावेश अनंगीकारे एक एव शब्दः त्रिलिंगकः द्विलिंगकः इति व्यवहारः कथं वा युज्येत इति चेत् अत्र उत्तरं विरुद्धलिंगमादाय शब्दाः अपि भिद्यन्ते। एकस्मिन्नेव शब्दे नानालिंग समावेशो नैव स्वीक्रियते, किन्तु लिंगभेदेन शब्दाः अपि भिन्ना एव स्वीक्रियन्ते। तथा सति केषाञ्चन शब्दानाम् अनेकलिंगवत्व व्यवहारः कथं युज्यते इत्युक्ते समान आनुपूर्विकत्वरूपसाजात्येन भिन्नेष्वपि शब्देषु अभेदमारोप्य तथा अनेकलिंगकत्व व्यवहारः शब्देषु जायते उपपद्यते इत्यर्थः। तथा च तटादिशब्देषु समानानुपूर्विकेषु लिंगत्रयं छागादिषु उभयं पदार्थादिषु एकम् इति बोध्यम्। तत्र भाष्योक्त पारिभाषिक लिंगस्य शब्दनिष्ठत्वादेव सर्वत्र अयं पदार्थः इयं व्यक्तिः इदं वस्तु इति व्यवहारः तटः तटी तटमिति व्यवहारश्च उपपद्यते। तथा हि स्तनकेशवती नारी स्याल्लोमशः पुरुषः स्मृतः इत्यादि लौकिक लिंगस्य अर्थे अविद्यमानत्वेपि परस्पर विरुद्ध पारिभाषिक लिंग भेदेन भिन्नानां तटादि शब्दानां पुंस्त्वादि तत्तल्लिंग प्रयुक्त कार्यानुभवः उपपद्यते। यदि तु लौकिक लिंगमिव भाष्योक्तं पारिभाषिक लिंगमपि अर्थनिष्ठं स्यात्, यथा लौकिकं लिंगं भाष्योक्तं पारिभाषिक लिंगमपि अर्थनिष्ठं स्यात् तर्हि स्त्रीव्यक्तावपचयात्मक स्त्रीत्वस्यैव सत्वेन तत्र इयं व्यक्तिः इत्येव प्रयोगः स्यात्, न तु अयं पदार्थः इदं वस्तु इति प्रयोगः। स्त्रियां पुंस्त्व नपुंसकत्वयोरभावात् एवं पुंसि उपचयात्मक पुंस्त्वस्यैव सत्वेन तत्र इयं व्यक्तिः इदं वस्तु इत्यादि प्रयोगो न स्यात्। पुंसि स्त्रीत्व नपुंसकत्वयोरभावात् उपचयाद्यवस्थानां परस्पर विरुद्धत्वेन एकस्मिन्नर्थे समावेशः संभवात् एकयैव कयाचिदवस्थया भाव्यमिति एकत्रार्थे कस्यचिदेकस्यैव लिंगस्य युक्तिसिद्धत्वात्। ततश्च एकत्रार्थे लिंगद्वयस्य लिंगत्रयस्य वा सुतराम् असंभवात्। लिंगस्य शब्दनिष्ठत्वे तु अर्थस्य सर्वथा लिंगराहित्येन पुंस्त्व स्त्रीत्वादि मात्रवाचक पदार्थ व्यक्त्यादि पदैः सह सामानाधिकरण्ये बाधकाभावः वर्तते। तस्मात् बाधकाभावात् सर्वत्र अयं पदार्थः इयं व्यक्तिः इदं वस्तु इत्यादि व्यवहारः सुतरां नितरां संगच्छते। एतावता लिंगं नामार्थः नाम लिंगमपि नामार्थः इति पक्षस्य उपस्थापनं कृतम्। अधुना संख्यानामार्थः इति पक्षस्य उपस्थापनं क्रियते। एवञ्च किम् आयातम् एतावता प्रबन्धेन यत् पाठितं जाति व्यक्ति लिंगमिति त्रिकं नामार्थ इति प्रतिपाद्य संख्यापि नामार्थ इति प्रतिपाद्यते। अधुना संख्यापि नामार्थः विभक्तीनां द्योतकत्वात्। अतएव आदिर्ञि टूडवः इति सूत्रे आदिरिति बहुत्वे एकवचनं
वाच्यत्वे अन्वय व्यतिरेकाभ्याम जसं विना नामार्थ बहुत्व प्रतीत्याभावपत्तेः इति ग्रंथेन संख्या नामार्थः इति प्रत्यपादयत् ग्रंथकृत्। अस्य मूलोक्तस्य कः आशयः स्पष्टं तत्र मूले किमपि काठिन्यं नास्ति, तथापि इतोपि विविच्य कथयामि। वैयाकरणानां मते संख्यापि प्रकृतेः अर्थः एकवचनादिकञ्च एकत्वाद्यर्थे तात्पर्यग्राहकमेव। अतएव दधि मधु इत्यादौ विनापि प्रत्ययं संख्यायाः प्रतीत्या तस्याः प्रकृत्यर्थत्वमेव वक्तुमुचितम्। अत्र इदं तु न वक्तव्यं यत् लुप्तविभक्तिस्मरणात् तत्तत् संख्याप्रतीतिः जायते, यतः विभक्तिलोपमजानतोऽपि पुरुषस्य नामतः नाम प्रातिपदिकादेव तस्याः प्रतीतिः जायते खलु। एवं तर्हि द्वेकयोर्द्विवचनेकवचने इत्यादि सूत्राणां व्यर्थता भवेदित्यपि न चिन्तनीयम्। यतोहि अस्मन्मते विभक्तीनां द्योतकत्वं वर्तते, तद्द्योतनाय हि तस्याः विधानस्य उपयोगः वर्तते एव। एवं तर्हि अनंत प्रकृतीनां शक्तिकल्पने गौरवं खलु इति चेत् कथयामः अत्र फलमुख गौरवं न दोषाय भवति, यतः अत्र प्रकृतिमात्रे तथा अगृहीत शक्तिकस्य बोधदर्शनात् तत्तद्विभक्ति विधानं द्योतकता संपादन फलपरमिति स्वीकारात्। एवंच विभक्ति द्वारा प्रकृत्यर्थ द्योतनमेव फलमिति अभिप्रायः। नेयमस्माकं कपोलकल्पना विभक्तीनां द्योतकता प्रतिपादनमिति अस्त्यत्र प्रमाणं शास्त्रीयमपि। अतएव नाम विभक्तीनां द्योतकत्वादेव आदिर्गी टूडवः इत्यत्र टुडवः इति बहुवचनं तद्विशेषणीभूते आदिशब्दे तु एकवचनम्। एतत् कथं संगच्छेत इति चेत् बहुत्वे एकवचनमिति स्वीक्रियते तत्र। अन्यथा तु जसः अभावे बहुत्वस्य अभानात् पाणिनिर्देशस्यैव असंगतिः स्यात्। तदित्थम् अन्वय व्यतिरेकाभ्यां साधयितुं शक्यते। तत्सत्त्वे तत्सत्त्वम् अन्वयः, तदभावे तदभावः व्यतिरेकः इति जानन्ति भवन्तः। बहुवारम् इदं प्रसङ्गादागतमस्ति अन्वय व्यतिरेकस्वरूपं कथं भवति इति। तत्सत्त्वे तत्सत्त्वम् अन्वयः, तदभावे तदभाव व्यतिरेकः इति। तथा हि प्रकृते कः उपयोगः अस्य इत्युक्ते संख्या प्रतिपादक प्रत्ययसत्त्वे एकत्वादि प्रतीतिः, संख्या प्रतिपादक प्रत्ययासत्त्वे तु एकत्वादि प्रतीतिः न। संख्या प्रतिपादक प्रत्ययासत्त्वे नाम प्रत्ययाभावे एकत्वादि प्रतीतिः न भवति इति। एवंच प्रकृते जसः अभावेपि बहुत्वस्य भानात् व्यतिरेक व्यभिचारस्य सत्वात् विभक्तीनां वाचकत्वं स्वीकर्तुं न शक्यते, यतः अत्र जस् प्रत्ययः नास्ति, तदभावेपि बहुत्वं भासते एव। अतः द्योतकत्वमेव विभक्तीनाम् अन्वय व्यतिरेक व्यभिचारात् अस्माभिः साधितम्। एतेन हि चतुष्कं नामार्थः इति पक्षोऽपि सिद्धः। अधुना कारकं नामार्थ इति पक्षस्य उपस्थापनं क्रियते। एतावता चतुष्कं नाम स्वार्थ द्रव्य लिंग संख्या इति चतुष्टयमागतं। तत्र एतत् चतुष्टयस्य नामार्थत्वम् इति निरूप्य पंचकं नाम कारकमपि अंतर्भाव्य स्वार्थ द्रव्य लिंग संख्या कारकाणि पंचकं प्रातिपदिकार्थ इति पक्षोपस्थापनाय ग्रंथकारेण एवं उपक्रम्यते। कारकमपि प्रातिपदिकार्थः इति पंचकं प्रातिपदिकार्थः। अत्र काचित् शंका भवति। दंडसत्त्वे घटसत्त्वं दंडाभावे घटाभाव इति अन्वय व्यतिरेकाभ्यां घटं प्रति यथा दंडस्य कारणत्वं स्वीक्रियते तथा टापः सत्त्वे स्त्रीत्व प्रतीतिः तदभावेन टापादीनामेव स्त्रीवाचकत्वं सिद्ध्यति तेन। एवमेव अमादि प्रत्ययेषु सत्स्वेव कर्मत्वादि प्रतीतिः संख्या प्रतीतिश्च तदभावेन इति द्वितीयादीनामेव कारकवाचकत्वं संख्यावाचकत्वं च फलति तत्सिद्धम्। एवंच अन्वय व्यतिरेकाभ्यां प्रत्ययस्यैव तद्वाच्यत्वम् इति तत् कथं पंचकं नामार्थः इति उच्यते, कथमयं पक्षः आद्रियते भवद्भिः इत्युक्ते अत्र समाधानमेवमस्ति भोः। अस्यापि पक्षस्य साधकयुक्तिरस्ति अस्माकं। यदि
प्रत्ययस्यैव लिंग संख्या कारक वाचित्वं स्यात् तदा दधि पश्यति, दधि तिष्ठति, मधु आनीयते इत्यादि स्थले प्रत्ययं विनापि लिंग संख्या कारकाणां प्रतीतिरेव न स्यात्। प्रत्ययं विना लिंग संख्या कारकाणां प्रतीतिरेव न स्यात्, न च तत्रापि लुप्त प्रत्ययस्य अनुसन्धानं कृत्वा लिंगादीनां प्रतीतिः संभवति इति शङ्क्यम्। प्रत्ययः आसीत्, स च प्रक्रियावशात् लुप्तः इति वैयाकरणा एव खलु जानन्ति, किन्तु अनधीत वैयाकरणः लौकिकोऽपि पुरुषः दधि पश्यति इति वाक्यं श्रुत्वा बोधमनुभवति। तस्मात् तदनुरोधेन नाम एतादृश अनुभवेन नाम्नः एव पंचकवाचकत्वम् अंगीकर्तव्यम्। प्रत्ययास्तु केवलं द्योतका एव इति वैयाकरणानां पक्षः वर्तते। एतच्च संख्यानामार्थ इति पक्षेपि इतः प्रागेव अस्माभिः निरूपितमासीत्। अतः अन्वय व्यतिरेकाभ्यां द्योतकत्व साधनाय कृतस्य विचारस्य पुनः न अत्र प्रस्तावः क्रियते विस्तरभयात्। पंचकं प्रातिपदिकार्थः इति पक्षस्तु सिद्धः एतावता। एतदेव मनसि निधाय भट्टोजिदीक्षितेन एकया कारिकया अयं सर्वोऽपि सिद्धान्तः संगृहीतः। एकं द्विकं त्रिकं चाथ चतुष्कं पंचकं तथा नामार्थ इति सर्वेऽमी पक्षाः शास्त्रे व्यवस्थिताः इति अस्यां कारिकायाम् एकं नाम स्वार्थं जातिः व्यक्तिर्वा, द्विकं जाति व्यक्ति, त्रिकं जाति व्यक्ति लिंगानि, चतुष्कं जाति व्यक्ति लिंग संख्याः, पंचकं जाति व्यक्ति लिंग संख्या कारकाणि इति पंचकं प्रातिपदिकार्थ इति नामार्थ इति सर्वेपि पक्षाः शास्त्रे व्यवस्थिताः, भाष्यादिषु ग्रन्थेषु प्रपञ्चिताः। अधुना एतत् पंचकं प्रातिपदिकार्थः इति प्रतिपाद्य षष्ठः कश्चन पक्षः उद्रीयते, षट्कं प्रातिपदिकार्थः इति शब्दमपि अंतर्भाव्य अत्र सः पक्षः आद्रीयते। तथा हि स्वार्थद्रव्यादिवत् शब्दस्यापि शाब्दबोधे भानं भवत्येव विशेषणतया। अतः शब्दोऽपि नामार्थः। अत्र पक्षे वाक्यपदीयकारिकायां कारिकां प्रमाणतया प्रदर्शयति ग्रंथकारः। तथा हि नसोऽस्ति प्रत्ययो लोके यः शब्दानुगमाद्रुते अनुविद्धमिव ज्ञानं सर्वं शब्देन भासते इति। अस्याः अयमाशयः यत् सर्वेषाम् अनुभवसिद्धोऽयं विषयः यल्लोके तादृशः शाब्दबोधात्मकः प्रत्ययो नाम ज्ञानं नास्ति यत्र शब्दरूपविशेषणभानं न भवति। यतः सर्वं ज्ञानं शाब्दबोधात्मकं शब्देन शब्दरूपविशेषणेन अनुविद्धं नाम नित्यसम्बद्धं भासते प्रतीयते इति कारिकायाः आशयः। अपि च अस्माकमपि अनुभवो वर्तते यत् विष्णुमुच्चारय इत्यादि प्रयोगैः शब्दस्य विशेषणत्वेन शाब्दबोधे भानं सिद्ध्यति। तद्वाक्यात् जाते बोधे यदि शब्दस्य विषयत्वं न स्यात् तर्हि केवलस्य अर्थस्य उच्चारणायोग्यत्वात् तादृशः प्रयोग एव असङ्गतः स्यात्। अर्थस्य उच्चारणं न सम्भवति, शब्दस्यैव उच्चारणं सम्भवति। अतः विष्णुमुच्चारय इत्युक्ते विष्णुशब्दमुच्चारय, तस्य यः अर्थः वर्तते तस्य तत्र प्रसङ्गः नास्ति। तस्मात् शाब्दबोधे विशेषणतया भासते शब्दः। अतः स्वार्थद्रव्यादिवत् शब्दोऽपि शाब्दबोधे भासते इति कृत्वा स्वीकर्तव्यमेव षट्कं प्रातिपदिकार्थ इति। तस्मात् अयमपि पक्षः सिद्धः। अत्र कश्चन प्रश्नः मनसि उदेति। अस्तु, भवद्भिः प्रतिपादितं महता प्रबन्धेन हरिकारिकया अस्मदनुभवेन च शब्दोऽपि शाब्दबोधविषये इति उक्तम् अङ्गीकृतं च। तथापि एकस्यैव शब्दस्य वाचकत्वं वाच्यत्वं च परस्परविरुद्धधर्मद्वयं कथं स्यात्? अतः शब्दस्य वाचकत्वमात्रम् अंगीकार्यं न तु तस्य शाब्दबोधे विषयत्वम् इति चेत् अत्र उत्तरं प्रश्नस्य अस्य वाक्यपदीये सयुक्तिकं समाधानं वर्तते, समीचीनं समाधानं तत्र वर्तते। तथा हि
ग्राह्यत्वं ग्राहकत्वं च द्वे शक्ति तेजसो यथा तथैव सर्वशब्दानाम् एते पृथगवस्थिते विषयत्वम् अनादृत्य शब्देर्नार्थ प्रकाश्यते इति। अयमाशयः ग्राह्यत्वं नाम बोध्यत्वं ग्राहकत्वं बोधकत्वं तेजसः नाम दीपादेः ग्राह्यत्व ग्राहकत्व रूपे द्वे शक्ति यथा तथा शब्दस्यापि बोध्यत्वं बोधकत्वम् उभयं संभवति। अपि च विषयत्वं नाम शाब्दबोध विषयत्वम् अत्र स्वं नाम शब्दः विषयत्वम् अनादृत्य नाम असंपाद्य शब्दैः नाम बोधकैः अर्थो न प्रकाश्यते अर्थो न बोध्यते इत्यर्थः। तत्र लौकिकं न्यायसम्मतं दृष्टान्तं कथयामि। एतत् कारिकानुगुणमेव वर्तते, अस्याः व्याख्याने एव तत्र प्रस्तुतः। घटादिद्रव्यस्य चाक्षुष प्रत्यक्षे दीपाद्यालोकसंयोगः कारणम् इति तु निर्विवादम्। यदा घटः द्रष्टव्यः इत्युक्ते चाक्षुष प्रत्यक्षः कदा जायते, यदा आलोकस्य प्रकाशस्य तत्र संयोगः वर्तते, तस्यैव कारणत्वम् इति निर्विवादम्। तथा च घट दीपाद्यालोक संयोगः घटस्यैव स्वस्यापि प्रत्यक्षं जनयति, घटस्य इव स्वस्यापि प्रत्यक्षं जनयति। विषय सन्निधाने सति दीपादि तेजसी शक्तिद्वयस्य लोके प्रत्यक्ष सिद्धत्वात्। नाम घटस्तु प्रकाश्यते तेन दीपेन, तथापि दीपोपि स्वयं प्रकाशते खलु। अतः स्वस्य प्रकाशकत्वं प्रकाश्यत्वं च उभयम् आयातम्। एवंच विषय सन्निधाने सति दीपादि तेजसी शक्तिद्वयस्य लोके प्रत्यक्ष सिद्धत्वं विषय एवं अर्थगोचर शब्दनिष्ठ शक्ति सहकृत एव शब्दः अर्थस्य स्वरूपस्य च बोधं जनयति। यथा च विषय असन्निधाने तु स एव आलोक संयोगः केवलं स्वरूपस्य प्रत्यक्षं जनयति। तथा अर्थे तात्पर्याभावे शब्दे च तात्पर्ये सति स एव शब्दः स्वनिष्ठ तादृशवृत्त्यैव स्वस्यैव बोधं जनयति। शब्दस्य शाब्दबोधे भाने न किंचित् बाधकं, तस्मात् शब्दोपि शाब्दबोधे विशेषणतया भासते इति सिद्धान्तः। एतावता शब्दोपि नामार्थः इति नाम पंचकसहितं शब्दोपि नामार्थः इति प्रस्तुतं, नाम षट्कं प्रातिपदिकार्थः इति। शब्दस्य शाब्दबोधे भानस्य फलं किम्, किमर्थं तथा स्वीक्रियते इत्युक्तौ तदधुना उच्यते। शब्दोपि शाब्दबोधे भासते इत्यत एव विष्णु शब्दमुच्चारय इत्यादौ अर्थोच्चारणा संभवात् शब्द प्रतीतिः। अतएव च अनुकरणेन अनुकार्य स्वरूप प्रतीतिः जायते। तथा हि स्वसदृश शब्दमात्र बोध तात्पर्यकोच्चारण विषयत्वम् अनुकरणत्वम्। अनुकरणत्वस्य लक्षणम्, अनुकरणत्वं किं भवति इति लक्षणं तत्र उपस्थापितं। स्वसदृश शब्दमात्र बोध तात्पर्यक उच्चारण विषयत्वम् अनुकरणत्वम्। अत्र स्वं पदेन अनुकरणं स्वीकार्यम्। अनुकार्यस्य लक्षणं तु स्वसदृश शब्द प्रतिपाद्यत्वे सति शब्दत्वम् अनुकार्यत्वम्। तत्र अनुकार्यात् अनुकरणं भिद्यते इति तयोः भेद विवक्षायाम् अनुकार्य स्वरूप प्रतिपादकत्वेन अर्थवत्वात् प्रातिपदिकत्वात् स्वादिसिद्धिः भवति। भेद पक्ष ज्ञापकः वर्तते अत्र भुवो उग्लुङ्लिटोः इति इत्यादि निर्देशः। तत्र हि भुवः इति षष्ठ्यन्त निर्देशः तदानीमेव संगच्छते यदा अनुकार्यानुकरणयोर्भेदः सिद्ध्यति स्वीक्रियते। यथा तस्मिन्नेव पक्षे तस्य अर्थवत्वं च सिद्ध्यति, अभेद पक्षे तु आनुपूर्वी मात्रार्थकत्वात् कस्यापि अर्थस्य अभावात् प्रातिपदिकत्वं न स्यात्। तदभावे च तन्निबन्धना विभक्तिरपि न भवति। अनुकार्याद् अनुकरणम् अभिन्नम् इति अभेद विवक्षायां तु अर्थवत्वाभावात् न प्रातिपदिकत्वं नापि पदत्वम्। अभेद पक्ष ज्ञापकस्तु भूसत्तायाम् इत्यादि निर्देशः। प्रातिपदिकत्व पदत्वाभावेपि भू इत्यादि साधु इत्येव भवति। अत्र शंका काचित् प्रसंगसंगत्या अपदं न प्रयुञ्जीत इत्यादि भाष्यात् एतादृश प्रयोगस्य असंभवात् असाधुत्वं खलु। यतः अभेद पक्षे अर्थवत्वाभावेन प्रातिपदिकत्वाभावात् पदत्वं नोपपद्यते।
तथा सति पदत्वाभावे लोके प्रयोगार्हत्वं कथमुच्यते इत्याशयेन शंका इयम् उत्थापिता। अत्र समाधानम् अपदमित्यस्य हि अपरिनिष्ठितम् इत्यर्थः। नेक्स्ट, परिनिष्ठितत्वञ्च अप्रवर्त नित्यविद्युद्देशतावच्छेदक अनाक्रान्तत्वम् इति। किं नाम परिनिष्ठितत्वम्? अप्रवर्त नित्यविद्युद्देशतावच्छेदक अनाक्रान्तत्वं परिनिष्ठितत्वम् इति। अस्य समन्वयः यथा रामः इति परिनिष्ठितम् इति उच्यते, नाम लोके प्रयोगार्हः। तत्र रामसु इत्यवस्थायाम् अप्रवर्तः यः नित्यविधिः ससजुषोरुः इति ऋत्वविधिः तस्य उद्देश्यतावच्छेदकं पदान्तत्वविशिष्टसत्वं, यतो हि पदान्ते सस्य सदुशब्दस्य च रुः स्यात् इत्यत्र पदान्तत्वविशिष्टसकारमुद्दिश्य ऋत्वविधानं कृतं। तस्मात् उद्देश्यं पदान्तत्वविशिष्टः सः उद्देश्यतावच्छेदकं पदान्तत्वविशिष्टसत्वम् उद्देश्यतावच्छेदकत्वं पदान्तत्वविशिष्टसत्वे इति। तेन तादृशे पदान्तत्वविशिष्टसत्वेन आक्रान्तः रामसु इति समुदायः यदः अत्र सः विधिः ऋत्वविधिः न प्रवृत्तः एतावता। तद अनाक्रान्तत्वञ्च रामसु इति समुदाये वर्तते। एतादृश उद्देश्यतावच्छेदक अनाक्रान्तत्वं रामः इत्यत्र यतः सः विधिः तत्र प्रवृत्तः, अतः इदं परिनिष्ठितम् इत्युच्यते। रामसु इति प्रकृति प्रत्ययोः पृथक् प्रतीति विषयकः समुदायस्तु न परिनिष्ठितः, यतो हि लोकेपि रामसु नाम रामः ग्रामं गच्छति इत्यपेक्षायां रामसु ग्राम अं गम ति इत्यादिकं नोच्यते खलु। अतः तत्र ग्रन्थकारः उपर्युक्त परिष्कारे दलसार्थक्यं स्वयं प्रदर्शयति अव्याप्त्यादि दोष वारणाय। तथा हि देवदत्तो भवति इत्यादौ तिंग तिंग इति निघाते जाते अतिङन्त पदपर तिङन्त स्वरूपोद्देश्यतावच्छेदक सत्वे अपरिनिष्ठितत्व वारणाय अप्रवर्तेरिति दलं दत्तं। तत्र अप्रवर्त इति दलम्, अप्रवर्त नित्य विद्युद्देशतावच्छेदकम् इत्युक्तं खलु, तत्र अप्रवर्त इत्यस्य इदं कार्यम्। अत्र नित्यविधिः एकवारं प्रवर्ता इति न दोषः। एवमेव स्वरति सूति सूयति धूयुदितो वा इति इड्विकल्प विधायक सूत्रस्य पाक्षिक प्रवर्तौ सेद्धा इत्यादौ असाधुत्व वारणाय नित्यविधि इति दलम्। अत्र वैकल्पिकत्वात् सेद्धा इत्यत्र अप्रवर्तावपि न दोषः, अतः सेधिदा सेद्धा इति उभयं साधु। अभेद पक्षे तु अर्थवदधातुर प्रत्ययः प्रातिपदिकम् इति सूत्रस्य अर्थवत्वरूप उद्देश्यतावच्छेदक अनाक्रान्तत्वात् सूत्राप्रवृत्तावपि भू इत्यादि परिनिष्ठित साधु शब्दौ पर्यायौ इति। नाम परिनिष्ठित शब्दः साधु शब्दः इति एतद् उभयमपि पर्यायतया पर्यायरूपेण प्रयुज्यते। अनुकरणस्य अनुकार्य स्वरूप बोधकत्वाभावेपि अनुकार्य स्वरूप प्रतीतिः सादृश्याख्य संबंधेन इति स्वीकार्यम्। यथा मैत्र सदृश पिंड दर्शने मैत्र स्मरणं भवति, एवं भू इत्याद्य अनुकरण ज्ञाने तादृश अनुकार्यस्य ज्ञानम् इति संक्षेपः। अधुना यह सर्वोऽपि पाठः नाम लिंगं प्रातिपदिकार्थ इत्यारभ्य षट्कं प्रातिपदिकार्थ इति पर्यन्तं यन् निरूपितं तस्य पठितस्य दृढीकरणाय पुनरेकवारं सम्पूर्णस्य पाठस्य सारः कथमस्ति इति पश्यामः। सारम् अत्र पाठे स्वार्थ द्रव्य लिंग संख्या कारकेषु जाति व्यक्ति नामार्थः इति पूर्वपाठे निरूपितत्वात् त्रिकं चतुष्कं पंचकं चेति नामार्थः इति विचारितं विस्तरेण। एवञ्च त्रिकं स्वार्थ द्रव्य लिंगानि अपि नामार्थ इति पक्षान्तरं प्रस्तूय तत्प्रसंगे लिंगं शब्दनिष्ठम् उत अर्थनिष्ठम् इति विचार्य शब्दनिष्ठमेव इति सिद्धान्तितं। ततः चतुष्कं स्वार्थ द्रव्य लिंग संख्या नामार्थः इति पक्षः साधितः। एवं दधिपश्यति इति स्थले प्रत्ययादिकं विनापि संख्याकारकयोः प्रतीतेः तावपि अंतर्भाव्य पंचकमेव प्रातिपदिकार्थः इति परमसिद्धान्तः उपस्थापितः।
एवमेव शब्दोपि शाब्दबोधे भासते इति शब्दस्यापि नामार्थत्वं स्वीकार्यम्। एकस्यैव शब्दस्य तेजोवत् ग्राह्यत्वं ग्राहकत्वं च उपपद्यते। अतएव विष्णुमुच्चारय इत्यत्र तस्य विशेषणत्वं विना अर्थस्य च उच्चारण असंभवात् शाब्दबोधे शब्दोपि विशेषणतया भासते इति कृत्वा पंचकेन सहितं शब्दः षट्कं नामार्थ इति पक्षोपि उपपादितः। तत्र वाक्यपदीयकारोक्तिश्च समर्थनाय प्रदर्शिता। अतएव अनुकरणेन अनुकार्य स्वरूप प्रतीतिः भवति इत्यपि प्रतिपादितं। तत्र किं नाम अनुकरणत्वम् इत्युक्ते स्वसदृश शब्दमात्र बोधतात्पर्यक उच्चारण विषयत्वम्। अत्र स्वं पदेन अनुकरणम्, अनुकार्यस्य लक्षणं तु स्वसदृश शब्द प्रतिपाद्यत्वे सति शब्दत्वम् अनुकार्यत्वम् इति। अनुकरण अनुकार्य स्वरूपमुक्त्वा ततः परिनिष्ठितत्वं नाम अप्रवर्तनित्य विद्युद्देशतावच्छेदक अनाक्रान्तत्वम् इति परिनिष्ठित स्वरूपमुक्त्वा तत्र दलसार्थक्यानि च प्रदर्शितानि भवद्भिः अधिगतानि सम्यक्तया इत्यनया रीत्या अयं पाठोपि समाप्तः। समाप्तश्च अयं नामार्थ इति वादः, यत्र पंचकं नामार्थ इति अस्माभिः सर्वं प्रतिपादितं। शुभं भूयात्।